नमस्कार मित्रों, पितृपक्ष का प्रारंभ हो चुका है और पितृपक्ष में अपने पितरों को प्रसन्न करने के लिए पितृ स्तोत्र का पाठ प्रतिदिन अवश्य ही करना चाहिए। आज की इस वीडियो में हम आपको व्यास के पितृ स्तोत्र का पाठ कराएंगे, तो इस वीडियो को ध्यान से अपने पितरों को याद करते हुए जरूर सुनिएगा और अंत में पितृ देवताभ्यो नमः 3 बार अवश्य ही लिखिएगा। तो चलिए हम पितृ स्तोत्र का पाठ करते हैं। श्री व्यासकृत पितृस्तोत्रम्। जाबालिरुवाच। गुरुन् वद्महाभाग वेदव्यास जगद्गुरु गुरुणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच। माता पिता गुरु श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः। पिन्तु ज्येष्ठकनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृतः। पत्न्यः पितामहादीनां तथैव गुरुवः स्मृतः। एतुषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः। पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः। तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदति। यत्नातु पितरं यस्तु क्रियत्पुण्यं च कारयेत्। स तप्तपुण्यफलं कोटि गुणमाप्नोत्यसंशयः। शृण्वक्षेः पितुस्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपद्मोद्भवं येन तुष्टाव पितरं सतम्। गुरुन् वद्महाभाग वेदव्यास जगद्गुरु गुरुणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच। माता पिता गुरु श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः। पिन्तु ज्येष्ठकनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृतः। पत्न्यः पितामहादीनां तथैव गुरुवः स्मृतः। एतुषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः। पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः। तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदति। यत्नातु पितरं यस्तु क्रियत्पुण्यं च कारयेत्। स तप्तपुण्यफलं कोटि गुणमाप्नोत्यसंशयः। शृण्वक्षेः पितुस्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपद्मोद्भवं येन तुष्टाव पितरं सतम्। गुरुन् वद्महाभाग वेदव्यास जगद्गुरु गुरुणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच। माता पिता गुरु श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः। पिन्तु ज्येष्ठकनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृतः। पत्न्यः पितामहादीनां तथैव गुरुवः स्मृतः। एतुषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरि प्रीतिमापन्ने। प्रीयन्ते सर्वदेवताः। पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः। तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदति। यत्नात्तु पितरं यस्तु क्रियत् पुण्यं च कारयेत्। स तप्तपुण्यफलं कोटि गुणमाप्नोत्य संशयः। शृण्वक्षेः पितुस्तोत्रं विष्णवे ब्रह्मणोदितं। नाभिपद्मोद्भवं येन तुष्टावपितरं सतम्। गुरुन् वद्महाभाग वेदव्यास जगद्गुरु। गुरुणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच। माता पिता गुरु श्रेयान् ज्येष्ठभ्राता पितामहः। श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः। पिन्तु ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा। पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृतः। पत्न्यः पितामहादीनां तथैव गुरुवः स्मृतः। एतुषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः। पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः। तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदति। यत्नात्तु पितरं यस्तु क्रियत् पुण्यं च कारयेत्। स तप्तपुण्यफलं कोटि गुणमाप्नोत्य संशयः। शृण्वक्षेः पितुस्तोत्रं विष्णवे ब्रह्मणोदितं। नाभिपद्मोद्भवं येन तुष्टावपितरं सतम्। गुरुन् वद्महाभाग वेदव्यास जगद्गुरु। गुरुणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच। माता पिता गुरु श्रेयान् ज्येष्ठभ्राता पितामहः। श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः। पिन्तु ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा। पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृतः। पत्न्यः पितामहादीनां तथैव गुरुवः स्मृतः। एतुषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः। पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः। तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदति। यत्नात्तु पितरं यस्तु क्रियत् पुण्यं च कारयेत्। स तप्तपुण्यफलं कोटि गुणमाप्नोत्य संशयः। शृण्वक्षेः पितुस्तोत्रं विष्णवे ब्रह्मणोदितं। नाभिपद्मोद्भवं येन तुष्टावपितरं सतम्। गुरुन् वद्महाभाग वेदव्यास जगद्गुरु। गुरुणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच। माता पिता गुरु श्रेयान् ज्येष्ठभ्राता पितामहः। श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः। पिन्तु ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा। पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृतः। पत्न्यः पितामहादीनां तथैव गुरुवः स्मृतः। एतुषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरि प्रीतिमापन्ने। प्रीयन्ते सर्वदेवताः। पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः। तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदति। यत्नात्तु पितरं यस्तु क्रियत्पुण्यं च कारयेत्। स तप्तपुण्यफलं कोटि गुणमाप्नोत्य संशयः। शृण्वक्षेः पितुस्तोत्रं विष्णवे ब्रह्मणोदितं। नाभिपद्मोद्भवं येन तुष्टाव पितरं सतम्। गुरुन् वद्महाभाग वेदव्यास जगद्गुरु। गुरुणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच। माता पिता गुरु श्रेयान् ज्येष्ठभ्राता पितामहः। श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः। पिन्तु ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा। पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृतः। पत्न्यः पितामहादीनां तथैव गुरुवः स्मृतः। एतुषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः। पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः। तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदति। यत्नात्तु पितरं यस्तु क्रियत्पुण्यं च कारयेत्। स तप्तपुण्यफलं कोटि गुणमाप्नोत्य संशयः। शृण्वक्षेः पितुस्तोत्रं विष्णवे ब्रह्मणोदितं। नाभिपद्मोद्भवं येन तुष्टाव पितरं सतम्। गुरुन् वद्महाभाग वेदव्यास जगद्गुरु। गुरुणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच। माता पिता गुरु श्रेयान् ज्येष्ठभ्राता पितामहः। श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः। पिन्तु ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा। पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृतः। पत्न्यः पितामहादीनां तथैव गुरुवः स्मृतः। एतुषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः। पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः। तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदति। यत्नात्तु पितरं यस्तु क्रियत्पुण्यं च कारयेत्। स तप्तपुण्यफलं कोटि गुणमाप्नोत्य संशयः। शृण्वक्षेः पितुस्तोत्रं विष्णवे ब्रह्मणोदितं। नाभिपद्मोद्भवं येन तुष्टाव पितरं सतम्। गुरुन् वद्महाभाग वेदव्यास जगद्गुरु। गुरुणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच। माता पिता गुरु श्रेयान् ज्येष्ठभ्राता पितामहः। श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः। पिन्तु ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा। पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृतः। पत्न्यः पितामहादीनां तथैव गुरुवः स्मृतः। एतुषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरि प्रीतिमापन्ने। प्रीयन्ते सर्वदेवताः। पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः। तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदति। यत्नात्तु पितरं यस्तु क्रियत् पुण्यं च कारयेत्। स तप्तपुण्यफलं कोटि गुणमाप्नोत्य संशयः। शृण्वक्षेः पितुस्तोत्रं विष्णवे ब्रह्मणोदितं। नाभिपद्मोद्भवं येन तुष्टाव पितरं सतम्। गुरुन् वद महाभाग वेदव्यास जगद्गुरु। गुरुणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच। माता पिता गुरु श्रेयान् ज्येष्ठभ्राता पितामहः। श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः। पिन्तु ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा। पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृतः। पत्न्यः पितामहादीनां तथैव गुरुवः स्मृतः। एतुषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः। पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः। तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदति। यत्नात्तु पितरं यस्तु क्रियत् पुण्यं च कारयेत्। स तप्तपुण्यफलं कोटि गुणमाप्नोत्य संशयः। शृण्वक्षेः पितुस्तोत्रं विष्णवे ब्रह्मणोदितं। नाभिपद्मोद्भवं येन तुष्टाव पितरं सतम्। गुरुन् वद महाभाग वेदव्यास जगद्गुरु। गुरुणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच। माता पिता गुरु श्रेयान् ज्येष्ठभ्राता पितामहः। श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः। पिन्तु ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा। पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृतः। पत्न्यः पितामहादीनां तथैव गुरुवः स्मृतः। एतुषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः। पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः। तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदति। यत्नात्तु पितरं यस्तु क्रियत् पुण्यं च कारयेत्। स तप्तपुण्यफलं कोटि गुणमाप्नोत्य संशयः। शृण्वक्षेः पितुस्तोत्रं विष्णवे ब्रह्मणोदितं। नाभिपद्मोद्भवं येन तुष्टाव पितरं सतम्।